నారాయణీయం దశకం 43. త్వామే కదా గురుమరుత్పరనాథవోడుం గాఢాధిరూఢగరిమాణమపారయంతి మాతా నిదాయ శయనే కిమిదం బతేతి ధ్యాయంత్యచేష్టత గృహేషు నివిష్టకశంకా తావద్విదూరముపకర్ణితఘోరఘోషా వ్యాజృంభిపాంసుపటలీ పరిపూరితాశः వాత్యావప్స కిల దైత్యవరస్పృణావాత్యాఖ్యో జహార జనమానసహారిణం త్వాం ఉద్దామపాంసుతిమిరాహృతదృష్టిపాతే ద్రష్టుం కిమప్యకుశలే పశుపాలలోకే హా బాలకస్య కిమితి త్వదుపాంతమాప్తా మాతా భవంతమవిలోక్య భృశం రురోద తావత్ సదానవవరోపి చ దీనమూర్తిః భావత్కభారపరిధారణలూనవేగः సంకోచమాపతదనుక్షతపాంసు ఘోషే వ్యతాయత భవజ్జననీ నినాదः రోదోపకర్ణనవసాదుపగమ్య గేహం క్రందస్సు నందముఖగోపకులేషు దీనः त्वां दानवस्त्वखिलं मुक्तिकरं मुमुक्षुः त्वय्य प्रमुञ्चति पपात वियत्प्रदेशात् रोदाकुलास्तदनु गोपगणा बहिष्टा पाषाणपृष्ठभुवि देहमतिस्तविष्टं प्रेक्षन्त हन्त निपतन्त ममुष्यवक्षा स्यक्षीणमेव च भवन्तमलं हसन्तम् ग्राव प्रताप परिभिष्ट गरिष्ठ देह भ्रष्टा सुदुष्ट तनुजोपरिदृष्टहासम् आज्ञानमम्बुजकरेण भवन्तमेत्य गोपाददुर्गिरिवर वरादिव नीलरत्नम् एकैकमासु परिगृह्य निकामनन्दं नन्दादिगोपवैरब्ध विचुम्बिताङ्गम् आदातु कामपरिशङ्कितगोपनारी हस्ताम्बुजप्रतीतितं प्रपतितं प्रणमो भवन्तं भूयोऽपि किन्नु कृणुमः प्रणतातिहारी गोविन्द एव परिपालयतात्सुतं नः इत्यादि मातरपितृप्रमुखैस्तदानीं सम्प्रार्थितस्त्वदवनाय विभो त्वमेव वातात्मकं तनुजमेव मयि प्रधुन्वन् वातोद्भवान् मम गदान् किमु नो धुनोषि किं वा करोमि पुनरप्यनिलालयेश निःशेषरोगशमनं मुहुरर्दये त्वां श्रीहरये नमः। नारायण अखिलगुरो भगवन्नमस्ते।